प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती अष्टादशाध्यायिनी अम्ब त्वामनुसंदधानि भगवद्गीते भवद्वेषिणी नमोस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दायत पात्रनेत्र येन त्वया भारत तैल पुनः प्रज्वालितो ज्ञानमया प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपाणये ज्ञानविद्याय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वक्षसुधीर्भोक्ता दुग्धं गीतामृतं महत वसुदेवसुतं देवं कंसचारुणमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतकाजयद्रचधला गांधारनीलोत्पला शल्यद्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थदन्तोत्कटं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरः ते पीयमानं मुदा भूयाद् भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुलं घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मावरुणेन्द्ररुग्रमरुतः स्तुद्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं विदुःसुरासुरगणाः देवाय तस्मै नमः ॐ श्री
परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः, मामका पाङ्गवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच, दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान्द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र सूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराकश्च द्विपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विभ्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्मागं तु विशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयः अश्वत्थामा विकर्णश्च सौमतस्तथैव च अन्ये च बहवः शूराः मदर्थेत्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनाद्योच्चैः शङ्खं दग्मौ प्रतापवान् तत शङ्खाश्च भैर्यश्च प्रणवानत गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलो भवत ततस्वेतैर्हयैर्युग्धे महति स्यन्दने स्थितौ
माधव पांडवश्चैव दिव्यौ शंखौ प्रदद्मतुः पांचजन्यं ऋषिकेशः देवदत्तं धनंजय पौंड्रं दग्मौ महाशंखं भीमकर्मा वृकोदरः अनंतविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वाशः शिखण्डी च महारथः हृष्कद्युम्नो विराकश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शंखान् दग्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणा हृदया निव्यदारयत लभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रा कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पांडवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेता निरीक्षेहं योद्धुकामानवस्थितान् तैर्मया सह योद्धव्यः अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्ष्येऽहम् य एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च मैक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्प्रापश्यत्स्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टः ऋषीदमिदमब्रवीत् अर्जुन उवाच
दृष्ट्वेलमं स्वजनं कृष्णा युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गांडीवं श्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशवा न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगाः सुखानि च स इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुरा पौत्राः श्याला सम्बन्धिनस्तथा एतान् नहन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं महि कृते निहत्य धातराष्ट्राण्यः का प्रीति स्या जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हस्त्वा सुखिनश्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं अज्ञेयमस्माभिः पापादत्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृच्छ्रम् अधर्मोऽभिभवत्युत अधर्माद्भिभवात् कृष्ण प्रदुष्यन्ति कुलस्क्रियः स्त्रीषु दुष्टाशु वा श्नेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानाङ्कुलस्य च पतन्ति पितरो ह्येषाम् लुप्तपिङ्गोदतक्रियाः दोषैरेतैः कुलज्ञानाः वर्णशङ्करकारकैः
उत्साद्यन्ते जाति धर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशृणुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनबुद्ध्यकाः यदि मामव्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमकरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनसङ्ख्ये रथोपस्थौ उपाविशत विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।